शिवाय। बोलिए श्री काशी विश्वनाथ महादेव की जय। श्री शिव परिवार भगवान की जय। ओम नमः पार्वती पतये हर हर महादेव हर। जय हो श्री काशी विश्वनाथ महादेव। श्री काशी विश्वनाथ महादेवाय नमः। श्री काशी विश्वनाथ महादेवाय नमः। श्री काशी विश्वनाथ महादेवाय नमो नमः। ભગવાન શ્રી કાશી વિશ્વનાથ મહાદેવજીને તથા મંદિરમાં તમામ દેવ દેવતાઓ બિરાજમાન છે, એમને આપણે બે હાથ જોડી નમસ્કાર કરી દેવાના કે શ્રી કાશી વિશ્વનાથ મહાદેવાય નમો નમઃ, શ્રી શિવ પરિવાર નમો નમઃ, નમસ્કાર। કાશી વિશ્વનાથ મહાદેવજીના પાટોત્સવ પર્વ નિમિત્ત તથા ચ સર્વ સેવાભાવી ભક્ત મન સંકલ્પ મનોકામના નિમિત્ત ભગવાન શ્રી કાશી વિશ્વનાથ મહાદેવજીને પખાર પૂજન તથા ચ અભિષેક પૂજનમ કે શ્રી ગણેશાય નમઃ, શ્રી કાશી વિશ્વનાથ મહાદેવાય નમો નમઃ। નેત્રયો પરસઃ, જળના લોટામાંથી આપણે આંખે પાણી અડાડી દેવાનું, બે હાથ જોડી ભગવાનનું આપણે ધ્યાન ધરી રાખવાનું। સૌ પ્રથમ ભગવાન ગણપતિ મહારાજને આપણે નમસ્કાર કરી દેવાના। ઓમ શ્રી મહાગણાધિપતયે નમો નમઃ। આપણા ઈષ્ટદેવને યાદ કરી એમના ચરણમાં નમસ્કાર કરી દેવાના। ઓમ શ્રી ઈષ્ટ દેવતાભ્યો નમઃ। આપણા કુળ દેવતા તથા કુળમાં જે દેવી દેવતાઓ પૂજાતા હોય એમને યાદ કરી એમના ચરણમાં નમસ્કાર કરી દેવાના। ઓમ શ્રી કુળ દેવતાભ્યો નમઃ। ઓમ શ્રી ગ્રામ દેવતાભ્યો નમઃ। ઓમ શ્રી સ્થાન દેવતાભ્યો નમઃ। ઓમ શ્રી વાસ્તુ દેવતાભ્યો નમઃ। ઓમ શ્રી લક્ષ્મી નારાયણાભ્યામ નમઃ। ઓમ શ્રી ઉમા મહેશ્વરાભ્યામ નમઃ। ઓમ શ્રી સચ્ચી પુરુષાભ્યામ નમઃ। ઓમ શ્રી વાણી હિરણ્યગર્ભાભ્યામ નમઃ। આપણા માતા, આપણા પિતા અને આપણા જે પિતૃ દેવતાઓ છે એમને યાદ કરી એમના ચરણમાં આપણે નમસ્કાર કરી દેવાના। ઓમ શ્રી માતા પિતૃ ચરણ કમલેભ્યો નમઃ। ઓમ શ્રી સર્વેભ્યો દેવેભ્યો નમઃ। ઓમ શ્રી સર્વેભ્યો બ્રાહ્મણેભ્યો નમઃ। ઓમ શ્રી એતદ કર્મ પ્રધાન દેવતા ભગવાન શ્રી કાશી વિશ્વનાથ મહાદેવાય નમો નમઃ। આપણા ગુરુજી હોય તો ગુરુજીનું નામ રહી એમના ચરણમાં નમસ્કાર કરી દેવાના અથવા ભગવાન બ્રહ્મા, વિષ્ણુ, મહેશ ભગવાનના ચરણમાં નમસ્કાર કરી દેવાના તે ગુરુ બ્રહ્મા, ગુરુ વિષ્ણુ, ગુરુ દેવો મહેશ્વર, ગુરુ સાક્ષાત પરબ્રહ્મ, તસ્મૈ શ્રી ગુરુવે નમઃ। શમભટ્ટે કપિલો ગજકર્ણવારંબોદરશ્ચ વિગતો વિઘ્નનાથો વિનાયક, ધૂમ્રકેતુર્ગણાಧ್ಯક્ષો ભારિચંદ્રો ગજાનનો, દ્વાદશૈતાनि નામાनि ગહપતે ગુરુરાજવે। વિદ્યારંભે વિવાહે ચ પ્રવેશે નિર્ગમે તથા સંગ્રામે સંકટે ચૈવ વિઘ્ન તસ્ય ન જાયતે। શુક્લાંબરં ધરં દેવં શશિવર્ણં ચતુર્ભુજં પ્રસન્नं વદनं ધ્યાયેत् સર્વવિઘ્નોપશાંતયે। સર્વમંગલમાંગલ્યે શિવે સર્વાર્થસાધિકે શરણ્યે ત્ર્યંબકે ગૌરી નારાયણી નમસ્તુતે। વક્રતુંડ મહાકાય સૂર્યકોટિ સમપ્રભ, નિર્વિઘ્नं કુરુ મે દેવ સર્વ કાર્યેષુ સર્વદા, શુભ કાર્યેષુ સર્વદા। હસ્તે જલમાધાય, જમણા હાથમાં પાણી રાખી જવાનું છે, એમાં બીલી પત્ર એક પધરાવી દેવાનું પાછળથી આપણે। ત્રણ વખત બધાએ વિષ્ણુ ભગવાનનું સ્મરણ કરી જવાનું। ઓમ વિષ્ણવે નમઃ, ઓમ વિષ્ણવે નમઃ, ઓમ વિષ્ણવે નમઃ। ઓમ વિષ્ણુર વિષ્ણુર વિષ્ણુર। શ્રીમદ્ભાગવત મહાપુરુષ્ય સંવત 2081ના ઓમ અત્રાદ્ય મહામંગલ્ય વરપ્રદ માસોત્તમ માસે પુણ્ય પવિત્ર ઉત્તમ માસે વૈશાખ માસે શુક્લ પક્ષે પંચમ્યામ તિથો શુક્રવાસરે મમ, મનમાં તમારું નામ લઈ જવાનું કે સેવા ભાવી ભક્ત, મમ, તમારું ગોત્ર બોલી જવાનું કે સેવા ભાવી ભક્ત ગોત્ર મમ, બધા એકવાર મમ બોલી જવાનું કે મમ, કે ભગવાન શ્રી કાશી વિશ્વનાથ મહાદેવજીની સાનિધ્યમાં શ્રી દીપનારાયણ ભગવાન। श्री सूर्य नारायण भगवान, श्री पार्वती माता, श्री अन्नपूर्णा माता, श्री गंगा माता, श्री नंदी भगवान, श्री कूर्मनारायण ભગવાનોની સાનિધ્યમાં, શ્રી શિવ પરિવાર ભગવાનોની સાનિધ્યમાં, બ્રાહ્મણ દ્વારા તથા ચ સર્વ સેવા ભાવી ભક્તજનો દ્વારા શ્રી કાશી વિશ્વનાથ મહાદેવ મંદિર પાટોત્સવ પર્વ નિમિત્ત તથા ચ સર્વ સેવા ભાવી ભક્ત મન સંકલ્પ મનોકામના નિમિત્ત તથા ચ સર્વ દર્શનાર્થી ભક્તજનો, સર્વ સેવા ભાવી ભક્તજનો, સર્વ યજમાનસ્ય મન સંકલ્પ મનોકામના નિમિત્ત તથા ચ સર્વ દર્શનાર્થી ભક્તજનો, સર્વ સેવા ભાવી ભક્તજનો, સર્વ યજમાનસ્ય કલ્યાણ અર્થે તથા ચ ભારત તથા વિશ્વ તથા સમગ્ર સંસારના સમગ્ર નાગરિક તથા સમગ્ર જીવાત્માના કલ્યાણ અર્થે, વિશ્વ કલ્યાણ અર્થે તથા ચ ભગવાન શ્રી કાશી વિશ્વનાથ મહાદેવ મંદિર પાટોત્સવ પર્વ નિમિત્ત ભગવાન શ્રી કાશી વિશ્વનાથ મહાદેવજીને પૂજા, અર્ચન, પ્રાર્થના, રુદ્રાભિષેક, જળ અભિષેક, નવગ્રહ મંત્ર જાપ, શ્રી શિવામૃતમ શિવાષ્ટકમ સ્તોત્રમ તથા ચ પખાર પૂજન તથા ચ સર્વદ્રવ્ય અભિષેક સ્નાન તથા ચ સેવાભાવી ભક્ત દ્વારા યથાશક્તિ શ્રી મહામૃત્યુંજય મંત્ર જપ મહમ કરીષ્યે. પાણી ભગવાનના ચરણમાં પધરાવી દેવાનું. બે હાથ જોડી ભગવાનના ચરણમાં આપણે નમસ્કાર કરી દેવાના કે સર્વ સેવાભાવી ભક્ત તથા ચ સર્વ જીવાત્મા મન સંકલ્પ મનોકામના પરિપૂર્ણ. ઓમ નમઃ શિવાય. જન્મ દોટો હાથમાં રહી જવાનો, તમારે દૂધ હાથમાં રહી જવાનું. ભગવાન ઉપર આપણે હવે ધીમે ધીમે અભિષેક કરવાનો છે અને આપણે ઓમ નમઃ શિવાયનો જપ અથવા તમને જે મહાદેવજીનો જપ આવડતો એ તમારે કરવાનો. ઓમ શ્રી કાશી વિશ્વનાથ મહાદેવાય નમો નમઃ. ઓમ ત્ર્યંબકં યજામહે સુગંધિં પુષ્ટિવર્ધનમ ઉર્વારુકમિવ બંધનાન મૃત્યોર્મુક્ષીયમામૃતાत्. ઓમ મૃત્યુંજય મહાદેવ ત્રાહિ મમ ગણનાબલમ જન્મ મૃત્યુ જરા વ્યાધિ વિવિધં કર્મ બંધને. સૌરાતે સોમનાથં જગદીશये મલ્લિકાર્જુનમુજ્જૈન્યા મહાકાલમ ઓમકારમ ઉમરેશ્વરભરણ્યા વૈદ્યનાથં જટાકિન્યા ભીમશંકરં સેતુવદ્ધેતુ રામેશં નાગેશં દારુકાવને વારાણસ્યાતુ વિશ્વેશં ત્ર્યંબકે ગૌતમી તરે મારે ઋગેદારં કુષ્મેશં જશિવારે તાनि જ્યોતિર્લિંગાણि સાયં પ્રાપ્ત નર સપ્ત જન્માત્મકં પાપં સ્મરણેન વિનશ્યતિ. ઓમ નમઃ શિવાય, ઓમ નમઃ શિવાય, ઓમ નમઃ શિવાય. ઓમ ત્ર્યંબકં યજામહે સુગંધિં પુષ્ટિવર્ધનં ઉર્વારુકમિવ. ઓમ નમો ભવાય સર્વારુદ્રાય મહાદેવાય શ્રીમાદ્રમગાય શિવાય જય ભલાન ઉમાર નિત્યમ નિવારણ નિત્યમ નિયંત્રાય મંત્રે ગોપત્રે દિનેન્દ્રાય સર્વદેવત્રાય વિશ્વ બ્રહ્મચાર્યે સપ્તમાનાય ત્રિયોગંગિતાય ચ વિશ્વમણે વિશ્વં રોજ વિશ્વમાગ્રે તરે નમો નમસ્તે સત્યાર ભૂતાનાં પ્રભવે સદા બ્રહ્મવક્રાય સર્વાય શંકરાય શિવાય ચ નમો તત્તુવાચન પતે પ્રજાનાપતે નમો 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 વિશ્વસ્ય વદે મહંતાવદે નમો નમઃ. નમો સહસ્રૈકાય સહસ્રભુજમનાવદે સહસ્રનેત્રવાદાય નમઃ સંજય કર્મણે નમો યારવર્યાણ્યાંગોજાય ચ ભક્તાનો ભવિષ્ય સંતાન પ્રભુ એવ શુદ્ધ મહાદેવ વાસુદેવ સહાજનમ પ્રસાદ્યામાતુ ભવતરા સપ્રભતિ. ઓમ શ્રી કાશી વિશ્વનાથ મહાદેવાય નમઃ. ઓમ ત્ર્યંબકં યજામહે સુગંધિં પુષ્ટિવર્ધનં ઉર્વારુકમિવ મુખ્યમામૃતાत्. ઓમ નમો ભવાય સર્વારુદ્રાય કૃષ્ણાંબુજય મહાદેવાય શ્રીમાધર્મકાય શિવાય જય દાનાય મૃતાન કુમાર ગુરુ નિત્યમ નૈવારો દસે દિનાકિન વિજય સત્ય ગુરે સદા વૈવરિતા સમાયના પ્રાણી નિત્યમ નિયંત્રણાય સુરીદુ મંત્રે ગોત્રે દિનેત્રાય આધાર સુરરંગિત્યાલમકાવત્રે સર્વદેવતાય વિશ્વ પ્રભજય મંદય બ્રહ્મચાર્ય તત્સમાનાય ત્રિયોગનમલિકાય વિશ્વમન વિશ્વમ ધ્રુજ વિશ્વમાતરિતલે નમો નમસ્તે સત્યાર ભૂતાનાં પ્રભવે સદા બ્રહ્મવક્ત્રાય સર્વાય ચંદ્રાય શિવાય ચ નમો દસ્તુ વાચન પ્રવિજાનાવતે નમો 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 વિશ્વસ્ય પતે મહંતાવતે નમો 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 સહસ્રહિતાય સહસ્રભુજમનાવતે સહસ્રનેત્રવાદાય નમો સંધ્યાય કર્મણે નમો યાર ભક્તાનુપવિનિત્ય સંજ્ઞાન પ્રભુ હે વસ્તુત્વ મહાદેવ વાસુદેવ ગાજનમ રસાર્યામાતુ ભવદ્રા ભક્તપ્રભુતિયં ત્રિકાશી મહાદેવાય નમો નમઃ. ઓમ ત્ર્યંબકં યજામહે સુગંધિં પુષ્ટિવર્ધનં ઉર્વારુકમિવ ઓમ નમો ભવાય સર્વરુદ્રાય વજ્રાય મહાદેવાય મહાદેવાય શિવાય. विश्वानाय मुकुदानन्दमनिधारिणे कुमार गुरुगणित्यं नैवारुदवे विनाकिनाविषयाय सत्यानुपदे धरावे दोहितात्माया गुणपराजितनित्यं नियतबन्धाय सुनेन्द्रगुणलभ्यते मन्त्रे मन्त्रे त्रिनेत्राय आधाय सुररञ्जचरमावत्रे सर्वदेवतुराय विष्णुपर्वजय उदारे तप्तमानाय त्रियोगं जिताय विश्वमन विश्वं जोज विश्वमावतरे नमो नमस्ते सत्यारभूतानां प्रभवे सदा ब्रह्मवक्त्राय सर्वै शङ्कराय शिवाय च नमः रसुवाच नमः गजानपते नमो नमः नमो विश्वस्य पते महन्तापते नमो नमः नमो सहस्रैकाय सहस्रभुजमनवजै सहस्रनेत्रवादाय नमः सञ्जय कर्मणे नमो यारवर्याण्यङ्गपजाय भक्तानुपते नित्यसञ्जनानुप्रभु एवस्तु महादेवासुदेवसाजनं प्रसादयामासु भवतरासत्वप्रपदियं त्रिकादिविश्वनाथ महादेवाय नमो नमः। ॐ त्र्यम्बकं जयामहे सुगन्धिं पुष्टिवर्धनं वार्गं गणानमत्यमुचमामृतादं नमो भवाय सर्वरुद्राय महादेवाय भीमातनमकाय देवाय जयिन्दानाय मगदानमजमजरात्ने कुमार गुरुवे नित्यं नैवार्विदवे दिनाकिन विद्याय सत्यानुपदे सदावे दोहितात्मायातनपराजितनित्यं यद्बन्धाय पुनैः मन्त्रे गोपुत्रे त्रिनेत्राय राजसुरसञ्जयारभ्यमुखापुत्रे सर्वदेवतुराय विश्वपर्वजय मदाय त्रि ब्रह्मचार्य तप्तमानाय त्रियोगब्रह्मजिताय विश्वमन विश्वं दुर्जविश्वमावतरिस्तरे नमः सत्यारभूतानां प्रभवे सदा ब्रह्मवक्त्राय सर्वाय शङ्कराय शिवाय नमः रघुवाच नमः रघुजानापते नमः नमः नमो विश्वस्य वरे महन्तावरे नमः नमः नमो सहस्रैकाय सहस्रभुजमनवरे सहस्रनेत्रपादाय नमः शङ्कराय कर्मणे नमो यारुपुर्याण्यङ्गभुजाय भक्तानुपविनित्यसञ्जनानवरप्रभु एवस्तु महादेवासुदेवगाजनं प्रसार्यामातु भवपुत्रा तत्त्वपतियं त्रिकादिविश्वनाथ महादेवाय नमो नमः। त्र्यम्बकं रजामि सुगन्धिं पुष्टिवर्धनं वार्गं ॐ नमो भवाय सर्वरुद्राय पुत्रनामपदे देवराय महादेवाय भीमाधर्मकाय देवाय जय निधानाय मुकुदानमणिमणिधातने कुमार गुरुविनित्यं नैवार्विदते विनाकिनविद्याय सत्यानुपदे सदा वैलोहितागमायाधनपुरारिनित्यं नियतमन्दाय पुनेन्दुररुद्रयन्त्रे गोपुत्रे दिनद्राय आधारदूरसञ्जयारभ्यमुखापुत्रे सर्वदेवतुराय विश्वप्रभुजय मुदाय त्रि ब्रह्मचार्ये तप्तमानाय त्रियोगं जिताय विश्वमन विश्वं ध्रुज विश्वमावतरिस्तरे नमो नमस्ते सत्यारभूतानां प्रभवे सदा ब्रह्मवक्त्राय सर्वाय शङ्कराय शिवाय च नमः रसुवाचन प्रभजानापते नमः नमः नमो विश्वस्य महन्तापते नमो नमः नमो सहस्रैकाय सहस्रभुजमनवरे सहस्रनेत्रपादाय नमः सङ्ख्याय कर्मणे नमो यानपर्याण्यङ्गपजाय भक्तानुपपि नित्यसञ्जनानपरब्रह्म एवस्तु महादेवासुदेवकारणं प्रसार्यामातु भवतरा तत्त्वप्रपदियं त्रिकाशिविश्वनाथ महादेवाय नमो नमः। ॐ त्र्यम्बकं जयामि सुगन्धिं पुष्टिवर्धनं वार्गं ॐ नमो भवाय सर्वरुद्राय महादेवाय भीमाधर्मकाय शिवाय जय मुकुदानमणिमणिधातने कुमार गुरुवे नित्यं नैवार्विदते विनाकिनविद्याय सत्यानुपदे सदा वैयोहिताधुमायासनपराजितनित्यं नियतगन्धाय सुरेन्द्रउदरक्षयन्त्रे गोपुत्रे दिनद्राय आधारदूरसञ्जयकरभीमकापुत्रे सर्वदेवतुराय विश्वपर्वजय मन्दाय विनय ब्रह्मचार्ये तप्तमानाय त्रियोगं जिताय विश्वमन विश्वं ध्रुज विश्वमावतरिस्तरे नमो नमस्ते सत्यारभूतानां प्रभवे सदा ब्रह्मवक्त्राय सर्वाय शङ्कराय शिवाय च नमो रसुवाच नमो रविजानपते नमो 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 विश्वस्य पते महन्तापते नमो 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 सहस्रैकाय सहस्रभुजमनवरे सहस्रनेत्रपादाय नमः सञ्जय कर्मणे नमो यारवर्याण्यङ्गभुजाय भक्तानुपपि नित्यसञ्जनानवरप्रभु हे वस्तु महादेवासुदेवसाजनं प्रसार्यामातु भवतरा सप्तगुरुपद्ये ॐ श्री काशी विश्वनाथ महादेवाय नमो नमः। ॐ त्र्यम्बकं जयामि सुगन्धिं पुष्टिवर्धनं वार्गं ॐ नमो भवाय सर्वरुद्राय वदनामुजने योगराय जगपति महादेवाय भीमाधर्मकाय शिवाय जय निधानाय मुकुदानमणिमणिधातने कुमार गुरुवे नित्यं नैवार्विदते विनाकिनविद्याय सत्यानुपदे सदा वैलोहितात्मायातनपराजितनित्यं नियतबन्धाय सुनेन्द्रगुणरक्षयन्त्रे गोपुत्रे दिनद्राय आधारदूरसञ्जयारभ्यमुखापुत्रे सर्वदेवतुराय विश्वपर्वजय मन्दाय त्रि ब्रह्मचार्ये तप्तमानाय त्रियोगं जिताय विश्वमन विश्वं ध्रुज विश्वमावतरिस्तरे नमो नमस्ते सत्यारभूतानां प्रभवे सदा ब्रह्मवक्त्राय सर्वाय शङ्कराय शिवाय च नमो रसुवाचन प्रभजानपते नमो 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 विश्वस्य वदे महन्तापते नमो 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 सहस्रैकाय सहस्रभुजमनवरे सहस्रनेत्रपादाय नमः सङ्ख्याय कर्मणे नमो यारुवर्याण्यङ्गभुजाय भक्तानुपपि नित्यसञ्जनानपरप्रभु हे वस्तुत्व महादेवासुदेवताजनं प्रसार्यामातु भवतरा तत्त्वप्रपद्ये ॐ श्री काशी विश्वनाथ महादेवाय नमो नमः। ॐ त्र्यम्बकं जयामि सुगन्धिं पुष्टिवर्धनं वार्गं ॐ नमो भवाय सर्वरुद्राय वजाजपतुनामदने देवराय जगपति महादेवाय भीमाधर्मकाय शिवाय जय इंसानाय मुकुदानमणिमणिधातने कुमार गुरुवे नित्यं नैवार्विदते विनाकिनविद्याय सत्यानुपदे सदा वैलोहिताधुमायातनपुराजितनित्यं नियतगन्धाय सुरेन्द्रमुदरक्षयन्त्रे गोपुत्रे दिनकराय आधारदूरसञ्जयारभ्यमुखापुत्रे सर्वदेवतुराय विश्वपर्वजय मन्दाय त्रि ब्रह्मचार्य तप्तमानाय त्रियोगं जिताय विश्वमन विश्वं ध्रुज विश्वमावतरिस्तरे नमो नमस्ते सत्यारभूतानां प्रभवे सदा ब्रह्मवक्त्राय सर्वाय शङ्कराय शिवाय च नमः रसुवाचन प्रभजानापते नमो नमः नमो विश्वस्य पदे महन्तापते नमो नमः नमो सहस्रैकाय। नमो यारोर्यान्यान्भवजाय भक्तानुकपिनित्यभिन्दनानुपर प्रभु हे वस्तुत्व महादेव वासुदेव साधनं प्रसारयामासु भवतरा ओम श्री काशी विश्वनाथ महादेवाय नमो नमः। त्र्यंबकं यजामहे सुगन्धिं पुष्टिवर्धनं द्वारकं ओम नमो भवाय सर्वरुद्रार्वचार्य उद्नामदे नित्य कविजन महादेवाय भीमाद्रमकाय शिवाय जय ईशानाय मकदान वज्रदासने कुमार उत्तम नित्यम नैके वार विदसे विनाकिन मिथ्या सत्य इसरावे गोविंदा कुमार अपराधि नित्यम नियत कंदाय श्री जोड़े मंत्रे कवत्रे त्रिनेत्राय यादाय सुदन जिज्ञा विमुखापुत्रे सर्वदेवतराय विश्वपर्वले मुंडाय त्रि ब्रह्मचार्य तत्तमानाय त्रियोबलं जिदाय विश्वमनिमित्तं सुजमित्तमादरितरे नमो नमस्ते सत्याल भूतानं प्रभवे सदा ब्रह्मा वक्त्राय सर्वाय शंकराय शिवाय नमो तत्त्वाय नमो प्रजानापते नमो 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 विश्वद्यपते महन्तापते नमो नमः। नमो शास्त्रीताय सहस्रभुजमुनापते सहस्रनेत्रपादाय नमो संख्याय कर्मणे नमो यानपर्यान्यान कवचाय भक्तान कवि नित्य चिन्तान परप्रभु एव स्तुत्वा महादेवा सुदेवताजनं प्रसादयामातु भवत्रासप्रभृतियं श्रीकाशी विश्वनाथ महादेवाय नमो नमः। ओम त्र्यंबकं यजामहे सुगन्धिं पुष्टिवर्धनं द्वारकं तथा ओम नमो भवाय सर्वरुद्रार्वटाय भूतनामृतनित्योग्राय महादेवाय भीमाधर्मकाय शिवाय च ईशानाय मुखदानं च मजधातने कुमार पुरवनित्यं नैवार विदते विनाशिना मिथ्याय सत्यादपदे सदा वै कविता समायातन पराधित नित्यं नियतकण्ठाय सुनिन्दुडरे मंत्रे पवित्रे त्रिनेत्राय आदाय सुरजय सर्वपुत्राय विश्वपर्वजय मुन्दाय त्रि ब्रह्मचार्य तप्तमानाय करियौनमजिताय विश्वमन विश्वं ध्वज विश्वमातरिस्तरे नमो नमस्ते सत्याय भूतानं प्रभवे सदा ब्रह्म वक्त्राय सर्वाय शंकराय शिवाय च नमो तत्त्वाय नमो प्रजानापते नमो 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 विश्वस्य परे महन्तापते नमो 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 सहस्रैकाय सहस्रभुजमुनापते सहस्रनेत्रपादाय नमो संख्याय कर्मणे नमो यारोर्यान्यान कवचाय भक्तानुकपि नित्य चिन्तान परप्रभु हे वस्तुत्व महादेवा सुदेवताजनं प्रसार्यामातु भवतरा सत्प्रभृतियं श्रीकाशी विश्वनाथ महादेवाय नमो नमो। त्र्यंबकं यजामहे सुगन्धिं पुष्टिवर्धनं द्वारकं मुख्यमामृता ओम नमो भवाय सर्वरुद्रार्वजाय पूर्णामदे नित्यग्राय कविनि महादेवाय भीमाधर्मकाय शिवाय जय ईशानाय मुखदान वज्रदासने कुमार गुरु नित्यं नैवार विदते विनाशिन विद्या सत्य पदे सदा देवयो हिताय धनपुरादित्य नित्यं नियतकण्ठाय सुरेन्द्र मंत्रे गोत्रे त्रिनेत्राय धरचतुर्दशं सर्वदेवतराय विश्वपर्वजय मुन्दाय त्रि ब्रह्मचार्य तत्तमानाय त्रियौनं च विश्वमने विश्वं ध्वज विश्वमातरितरे नमो नमस्ते सत्याय भूतानां प्रभवे सदा ब्रह्म रुद्राय सर्वाय शंकराय शिवाय च नमो तत्त्वाय नमो प्रजानापते नमो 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 विश्वस्य पदे महन्तापते नमो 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 सहस्रैकाय सहस्रभुजमुनापते सहस्रनेत्रपादाय नमो संख्याय कर्मणे नमो हि आनपर्यान्यान्तो भक्तानुकपि नित्य चिन्तानं प्रभु हे वस्तुत्व महादेवा सुदेवताजनं प्रसादयामास भवतरा सत्प्रपद्ये ओम श्री काशी विश्वनाथ महादेवाय नमो नमः। ओम देवी गंगाधर महादेव देवी उत्तरा देवा देव्यादि मनस्तान कर्मण में प्रभु चंद्रमौली च विनाकिनी कृतिका देव्यादि मनस्तान कर्मण में प्रभु कारव्यार धनुरे प्रत्यर्गणानि सुधना दिव्यादि मनस्तान कर्मण में प्रभु मृत्युंजय मारुद्र पंचमुख महेश्वरा दिव्यादि मनस्तान कर्मण में प्रभु मंदात्मक महेश्वर मारोग निवारका दिव्यादि मनस्तान कर्मण में प्रभु दिनेत्र लिंग ज्योति प्रकाशका दिव्यादि मनस्तान कर्मण में प्रभु कैलासपति देवति पुररणात्मका दिव्यादि मनस्तान कर्मण में प्रभु ओंकार ज्योति रूपार ब्रह्म ज्योति स्वरूपिणा दिव्यादि मनस्तान कर्मण में प्रभु इंदम शिवाष्टकम स्तोत्रम प्रातरुद्धार परेगा दिव्यादि मनस्तान कर्मण में प्रभु तस्यादुम निग्रह बंधा समनोरति प्रभु श्री शिवाष्टकम शिवाष्टकम स्तोत्रम संपूर्ण ओम श्री काशी विश्वनाथ महादेवाय नमो नमः। ओम प्रेम गंगाधर महादेव ने सदा देवा दिव्यादि मनस्तान कर्मण में प्रभु ध्वज चंद्रमौली कविनाकिनी त्रिजापतिया दिव्यादि मनस्तान कर्मण में प्रभु कारव्यार धरो देव रक्षगण निधुडना दिव्यादि मनस्तान कर्मण में प्रभु मृत्युंजय मारुद्र पंचमुख महेश्वरा दिव्यादि मनस्तान कर्मण में प्रभु मंदास्तक महेश्वर मारु परिवार का दिव्यादि मनस्तान कर्मण में प्रभु त्रिनेत्रिंग रूपाय आत्मज्योति प्रकाशका दिव्यादि मनस्तान कर्मण में प्रभु कैलासपति देवति पुरदनात्मका दिव्यादि मनस्तान कर्मण में प्रभु ओंकार ज्योति रूपार ब्रह्म ज्योति स्वरूपिणा दिव्यादि मनस्तान कर्मण में प्रभु इंदम शिवात्मक स्तोत्रम प्रातरुद्धारपतिरा दिव्यादि मनस्तान कर्मण में प्रभु तस्यादुम निग्रहं बंधा समरोरति प्रभु इति श्री शिवात्मकं शिवात्मकं स्तोत्रं संपूर्ण श्री काशी विश्वनाथ महादेवाय नमः। श्री काशी विश्वनाथ महादेवाय नमः। श्री काशी विश्वनाथ महादेवाय नमः। ओम प्रेम गंगाधर महादेव ने श्री उत्तरा देवा दिव्यादि मनस्तान कर्मण में प्रभु सूर्य चंद्र मौर्य के विनाशिनी प्रजापति दिव्यादि मनस्तान कर्मण में प्रभु कारव्यार धरो देव रक्षगण निशोधना दिव्यादि मनस्तान कर्मण में प्रभु मृत्युंजय मारुद्र पंचमुख महेश्वरा दिव्यादि मनस्तान कर्मण में प्रभु। वन्दात्तकमहेश्वर मारोग निवारक आदि मनप्राण क्रमणमयी प्रभु दिनेन्द्रिक रूपाय आत्मज्योति प्रकाशक आदि मनप्राण क्रमणमयी प्रभु पैयात दीपति देवति पुराणात्मक आदि मनप्राण क्रमणमयी प्रभु ओंकार ज्योति रूपाय ब्रह्म ज्योति स्वरूपिणी आदि मनप्राण क्रमणमयी प्रभु इंदं शिवास्तकम स्तोत्रं प्रातरुकार पठित आदि मनप्राण क्रमणमयी प्रभु तस्यासं निकरं बन्ध समरोरति प्रभु इति श्री शिवामठं शिवास्तकम स्तोत्रं संपूर्ण। ओम श्री काशी विश्वनाथ महादेवाय नमो नमः। ओम ब्रह्मा मुरारी त्रिपुरांतकारी भानु सति भूमित्र उदत्त गुरु यपुर श्री राहु केतु भद्र विग्रह कांति ग्रह भवन्तु। ओम ह्रीं सूर्याय नमः, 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 ह्रीं सूर्याय नमः। ओम ब्रह्मा मुरारी त्रिपुरांतकारी भानु सति भूमित्र उदत्त गुरु यपुर श्री राहु केतु भद्र विग्रह कांति ग्रह भवन्तु। ओम ह्रीं चंद्राय नमः, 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 ह्रीं चंद्राय नमः। ओम ब्रह्मा मुरारी त्रिपुरांतकारी भानु सति भूमित्र उदत्त गुरु यपुर श्री राहु केतु भद्र विग्रह कांति ग्रह भवन्तु। ओम ह्रीं भौमाय नमः, ह्रीं भौमाय नमः, ह्रीं भौमाय नमः। ओम ह्रीं भौमाय नमः, ह्रीं भौमाय नमः, ह्रीं भौमाय नमः। ओम ह्रीं भौमाय नमः, ह्रीं भौमाय नमः। ओम ब्रह्मा मुरारी त्रिपुरांतकारी भानु सति भूमित्र उदत्त गुरु यपुर श्री राहु केतु भद्र विग्रह कांति ग्रह भवन्तु। ओम ह्रीं बुद्धाय नमः, ह्रीं बुद्धाय नमः, ह्रीं बुद्धाय नमः। ओम ह्रीं बुद्धाय नमः, ह्रीं बुद्धाय नमः, ह्रीं बुद्धाय नमः। ओम ह्रीं बुद्धाय नमः, ह्रीं बुद्धाय नमः। ओम ब्रह्मा मुरारी त्रिपुरांतकारी भानु सति भूमित्र उदत्त गुरु यपुर श्री राहु केतु भद्र विग्रह कांति ग्रह भवन्तु। ओम ह्रीं बृहस्पतये नमः, ह्रीं बृहस्पतये नमः, ह्रीं बृहस्पतये नमः। ओम ह्रीं बृहस्पतये नमः, ह्रीं बृहस्पतये नमः, ह्रीं बृहस्पतये नमः। ओम ह्रीं बृहस्पतये नमः, ह्रीं बृहस्पतये नमः। ओम ब्रह्मा मुरारी त्रिपुरांतकारी भानु सति भूमित्र उदत्त गुरु यपुर श्री राहु केतु भद्र विग्रह कांति ग्रह भवन्तु। ओम ह्रीं शुक्राय नमः, ह्रीं शुक्राय नमः, ह्रीं शुक्राय नमः। ओम ह्रीं शुक्राय नमः, ह्रीं शुक्राय नमः, ह्रीं शुक्राय नमः। ओम ह्रीं शुक्राय नमः, ह्रीं शुक्राय नमः। ओम ब्रह्मा मुरारी त्रिपुरांतकारी भानु सति भूमित्र उदत्त गुरु यपुर श्री राहु केतु भद्र विग्रह कांति ग्रह भवन्तु। ओम ह्रीं शनिश्चराय नमः, ह्रीं शनिश्चराय नमः, ह्रीं शनिश्चराय नमः। ओम ह्रीं शनिश्चराय नमः, ह्रीं शनिश्चराय नमः, ह्रीं शनिश्चराय नमः। ओम ह्रीं शनिश्चराय नमः, ह्रीं शनिश्चराय नमः। ओम ब्रह्मा मुरारी त्रिपुरांतकारी भानु सति भूमित्र उदत्त गुरु शुक्र शनि राहु केतु भद्र विग्रह कांति ग्रह भवन्तु। ओम ह्रीं राहवे नमः, ह्रीं राहवे नमः, ह्रीं राहवे नमः। ओम ह्रीं राहवे नमः, ह्रीं राहवे नमः, ह्रीं राहवे नमः। ओम ह्रीं राहवे नमः, ह्रीं राहवे नमः। ओम ब्रह्मा मुरारी त्रिपुरांतकारी भानु सति भूमित्र उदत्त गुरु राहु केतव सर्वे ग्रह कांति ग्रह भवन्तु। ओम ह्रीं केतवे नमः, ह्रीं केतवे नमः, ह्रीं केतवे नमः। ओम ह्रीं केतवे नमः, ह्रीं केतवे नमः, ह्रीं केतवे नमः। ओम ह्रीं केतवे नमः, ह्रीं केतवे नमः। ओम श्री काशी विश्वनाथ महादेवाय नमो नमः। श्री शिव परिवार नमो नमः। ओम त्र्यंबकं यजामहे सुगन्धिं पुष्टिवर्धनं वार्कं मृत्युमुक्षमामृतागं मृत्युंजय महादेव त्राहि मम गणागतं जन्म मृत्यु जराधि कर्म बंधने। ओम तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्र प्रचोदयात्। ओम नमः संभवाय च मयो भवाय च नमः शंकराय च महेश्वराय च नमः शिवाय च शिवतराय च। वन्दे देव उमापतिं गुरुगुरु वन्दे जगत्कारणं वन्दे पन्नगभूषणं मुगधरं वन्दे पशूनां पतिं वन्दे सूर्यशशाङ्कभानुनयनं वन्दे मुकुन्दप्रियं वन्दे भक्तजनाश्रयं च वरदं वन्दे शिवं शङ्करम्। ॐ श्रीकान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिविद्यां नगम्यं वन्दे विष्णु भवभयहरं सर्वलोकैकनाथनं कर्पूरगौरं करुणावतारं संसारसारं भुजगेन्द्रहारं सदा वसन्तं हृदयारविन्दे भं भवानी सहितं नमामि। वासुदेव सुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरु। मङ्गलं भगवान् शम्भु मङ्गलं वृषभध्वज मङ्गलं पार्वतीनाथ मङ्गलाय तनोहर मङ्गलं भगवान् विष्णु मङ्गलं गरुडध्वज मङ्गलं पुण्डरीकाक्षो मङ्गलाय तनोहरे। सर्वमङ्गल माङ्गल्ये शिवे सर्वार्थ साधिके शरण्ये त्र्यम्बके गौरी नारायणी नमस्तुते। वक्रतुण्ड महाकाय सूर्यकोटि समप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा शुभकार्येषु सर्वदा। ब्रह्मा मुरारी पुरांतकारी भानु सति भूमित्र उदच्च गुह्य शुक्र शनि राहु केतव सर्वे ग्रह कांति ग्रह भवन्तु। ओम तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्र प्रचोदयात्। ओम नमः शंभवाय च मयो भवाय च नमः शंकराय च महेश्वराय च नमः शिवाय च शिवतराय च। ओम श्री काशी विश्वनाथ महादेवाय नमो नमः। ओम श्री गणपति गजानन जी महाराज हनुमान जी महाराज चंड भैरवाय नमः बटुक भैरवाय नमः कार भैरवाय नमः लक्ष्मी नारायण भगवान नवग्रह भगवान सर्व पितृ देवता नंदी भगवान कुर्म नारायण भगवान द्वार देवता नवगुरु नाग देवता कुबेर भगवान। मृत्योर्मोक्षीयमामृत। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धन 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 मृत्योर्मोक्षीयमामृत। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धन। मृत्योर्मोक्षीयमामृतात्। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धना मृत्योर्मोक्षीयमामृतात्। ॐ मृत्युञ्जयो महादेव त्राहि मां शरणागतं जन्म मृत्यु जरा व्याधि पीडितं कर्मबन्धने। ॐ मृत्युञ्जयो महादेव त्राहि मां शरणागतं जन्म मृत्यु जरा व्याधि पीडितं कर्मबन्धने। मृत्युञ्जयो महादेव त्राहि मां शरणागतं जन्म मृत्यु जरा व्याधि पीडितं कर्मबन्धने। मृत्युञ्जयो महादेव त्राहि मां शरणागतं जन्म मृत्यु जरा व्याधि पीडितं कर्मबन्धने। मृत्युञ्जयो महादेव त्राहि मां शरणागतं जन्म मृत्यु जरा व्याधि पीडितं कर्मबन्धने। मृत्युञ्जयो महादेव त्राहि मां शरणागतं जन्म मृत्यु जरा व्याधि पीडितं कर्मबन्धने। मृत्युञ्जयो महादेव त्राहि मां शरणागतं जन्म मृत्यु जरा व्याधि पीडितं कर्मबन्धने। मृत्युञ्जयो महादेव त्राहि मां शरणागतं जन्म मृत्यु जरा व्याधि पीडितं कर्मबन्धने। मृत्युञ्जयो महादेव त्राहि मां शरणागतं जन्म मृत्यु जरा व्याधि पीडितं कर्मबन्धने। मृत्युञ्जयो महादेव त्राहि मां शरणागतं जन्म मृत्यु जरा व्याधि पीडितं कर्मबन्धने। मृत्युञ्जयो महादेव त्राहि मां शरणागतं जन्म मृत्यु जरा व्याधि पीडितं कर्मबन्धने। मृत्युञ्जयो महादेव त्राहि मां शरणागतं जन्म मृत्यु जरा व्याधि पीडितं कर्मबन्धने। मृत्युञ्जयो महादेव त्राहि मां शरणागतं जन्म मृत्यु जरा व्याधि पीडितं कर्मबन्धने। मृत्युञ्जयो महादेव त्राहि मां शरणागतं जन्म मृत्यु जरा व्याधि पीडितं कर्मबन्धने। मृत्युञ्जयो महादेव त्राहि मां शरणागतं जन्म मृत्यु जरा व्याधि पीडितं कर्मबन्धने। मृत्युञ्जयो महादेव त्राहि मां शरणागतं जन्म मृत्यु जरा व्याधि पीडितं कर्मबन्धने। मृत्युञ्जयो महादेव त्राहि मां शरणागतं जन्म मृत्यु जरा व्याधि पीडितं कर्मबन्धने। मृत्युञ्जयो महादेव त्राहि मां शरणागतं जन्म मृत्यु जरा व्याधि पीडितं कर्मबन्धने। मृत्युञ्जयो महादेव त्राहि मां शरणागतं जन्म मृत्यु जरा व्याधि पीडितं कर्मबन्धने। मृत्युञ्जयो महादेव त्राहि मां शरणागतं जन्म मृत्यु जरा व्याधि पीडितं कर्मबन्धने। मृत्युञ्जयो महादेव त्राहि मां शरणागतं जन्म मृत्यु जरा व्याधि पीडितं कर्मबन्धने। मृत्युञ्जयो महादेव त्राहि मां शरणागतं जन्म मृत्यु जरा व्याधि पीडितं कर्मबन्धने। मृत्युञ्जयो महादेव त्राहि मां शरणागतं जन्म मृत्यु जरा व्याधि पीडितं कर्मबन्धने। मृत्युञ्जयो महादेव त्राहि मां शरणागतं जन्म मृत्यु जरा व्याधि पीडितं कर्मबन्धने। मृत्युञ्जयो महादेव त्राहि मां शरणागतं जन्म मृत्यु जरा व्याधि पीडितं कर्मबन्धने। मृत्युञ्जयो महादेव त्राहि मां शरणागतं जन्म मृत्यु जरा व्याधि पीडितं कर्मबन्धने। मृत्युञ्जयो महादेव त्राहि मां शरणागतं जन्म मृत्यु जरा व्याधि पीडितं कर्मबन्धने। मृत्युञ्जयो महादेव त्राहि मां शरणागतं जन्म मृत्यु जरा व्याधि पीडितं कर्मबन्धने। मृत्युञ्जयो महादेव। त्राहि मां शरणागतं जन्म मृत्यु जरा व्याधि पीडितं कर्म बन्धने मृत्युञ्जयो महादेव त्राहि मां शरणागतं जन्म मृत्यु जरा व्याधि पीडितं कर्म बन्धने। ब्रह्मा मुरारी त्रिपुरान्तकारे भानु शशि भूमि सुतो बुधश्च गुरु शुक्रा शनि राहु केतव सर्वे ग्रहा शान्तिकरा भवन्तु। ब्रह्मा मुरारी त्रिपुरान्तकारे भानु शशि भूमि सुतो बुधश्च गुरु शुक्रा शनि राहु केतव सर्वे ग्रहा शान्तिकरा भवन्तु। ब्रह्मा मुरारी त्रिपुरान्तकारे भानु शशि भूमि सुतो बुधश्च गुरु शुक्रा शनि राहु केतव सर्वे ग्रहा शान्तिकरा भवन्तु। ब्रह्मा मुरारी त्रिपुरान्तकारे भानु शशि भूमि सुतो बुधश्च गुरु शुक्रा शनि राहु केतव सर्वे ग्रहा शान्तिकरा भवन्तु। ब्रह्मा मुरारी त्रिपुरान्तकारे भानु शशि भूमि सुतो बुधश्च गुरु शुक्रा शनि राहु केतव सर्वे ग्रहा शान्तिकरा भवन्तु। ब्रह्मा मुरारी त्रिपुरान्तकारे भानु शशि भूमि सुतो बुधश्च गुरु शुक्रा शनि राहु केतव सर्वे ग्रहा शान्तिकरा भवन्तु। ब्रह्मा मुरारी त्रिपुरान्तकारे भानु शशि भूमि सुतो बुधश्च गुरु शुक्रा शनि राहु केतव सर्वे ग्रहा शान्तिकरा भवन्तु। ब्रह्मा मुरारी त्रिपुरान्तकारे भानु शशि भूमि सुतो बुधश्च गुरु शुक्रा शनि राहु केतव सर्वे ग्रहा शान्तिकरा भवन्तु। ब्रह्मा मुरारी त्रिपुरान्तकारे भानु शशि भूमि सुतो बुधश्च गुरु शुक्रा शनि राहु केतव सर्वे ग्रहा शान्तिकरा भवन्तु। ब्रह्मा मुरारी त्रिपुरान्तकारे भानु शशि भूमि सुतो बुधश्च गुरु शुक्रा शनि राहु केतव सर्वे ग्रहा शान्तिकरा भवन्तु। ब्रह्मा मुरारी त्रिपुरान्तकारे भानु शशि भूमि सुतो बुधश्च गुरु शुक्रा शनि राहु केतव सर्वे ग्रहा शान्तिकरा भवन्तु। त्रिपुरान्तकारे भानु शशि भूमि सुतो बुधश्च गुरु शुक्रा शनि राहु केतव सर्वे ग्रहा शान्तिकरा भवन्तु। त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनात् मृत्योर्मोक्षीयमामृत मृत्युञ्जयो महादेव त्राहि मां शरणागतं जन्म मृत्यु जरा व्याधि पीडितं कर्मबन्धने। બોલીએ શ્રી કાશી વિશ્વનાથ મહાદેવ કી જય. ઓમ નમઃ પાર્વતી પતયે હર હર મહાદેવ હર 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 ભોળાનાથ કરી દે સબકા બેડા પાર મહાદેવ હર. જય ગિરનારી ભરોસા મારી શિખર પર બેસ બગડીએ મારી નહીં લોટાવી ખાલી જગા તારી. आंखों की ज्योति कलेजी का मंजर अरे निरंजन भरा कर भगवान श्री काशी विश्वनाथ महादेव जी सबका भरा कर महादेव हर। आदेश। આદેશ આદેશ, દુઃખ હર સુખ કર સબકા ભલા કર મહાદેવ હર. બાકી છે.